ॐ नमो भगवते वासुदेवाय कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् अथ श्रीमद्भागवते प्रथमस्कन्दः प्रथमोऽध्यायः जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो यताविनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमही धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत् योन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुद्यतेऽत्र कृतिभिः शुश्रूषु निगमकल्पतरोर्गलितं पलं शुकमुखाद् पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयशौनकादयः सत् स्वर्गाय लोकाय सहस्रसममासत तयेकदातु मुनयः प्रातर्हुत हुताग्नयः सत्कृतं सूतमासीनं पप्रच्छुरिं दमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानग आख्यातान्यप्यधीतानि धर्मशास्त्राणि यानिुत यानि वेदविदां श्रेष्ठः भगवान् बादरायणः अन्ये च मुनयःसूत परावरविदो विदुः वेत्तत्वं सौम्यतत्सर्वम् तत्त्वतस्तदनुग्रहात् ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितम् पुंसाम् एकान्ततश्रेयः तन्न शंसितुमर्हसि प्रायेणाल्पायुषः सभ्यकलावस्मिन् युगे जनाः मन्दा सुमन्दमतयः मन्दभाग्याह्युपदृताः भूरिणि भूरिकर्माणि श्रोतव्यानि विभागशः अतः तत्र यत्सारं समुद्धृत्य मनीषया ब्रूहिणश्रद्दधानानां येनात्मा सम्प्रसीदति सूतजानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्न शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुं यस्यावतारोभूतानां क्षेमाय च भवाय च आपन्न संसृतिं घोरां यन्नाम विवशोऽ गृणन् तत सद्यो विमुच्येत यद्भिभेति स्वयं भयं मुनय प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्दुन्यापोनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽ्यकर्मणः शुद्धिकामो न शृणुयात् यशकलिमलापहं तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहिनश्रद्दधानानां लीलया दधतः कलाः अताख्याहि हरेर् धीमन् अवतारकथाशुभाः लीलाविदतस्वैरम् ईश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणाहरेः त्वं न सन्दर्शितो धात्रा दुस्तरं निस्तितीर्षतां कलिं सत्त्वहरं पुंसां कर्णधारयिवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठमधुनोपेते धर्मकं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्री गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथमहाराज की जै हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे ॐ तत्सत्